Hari Om and welcome to all the Divine Atma Jyotis to today's Gita Yoga session. नमो भगवते ओम नमो भगवते वासुदेवाय ओम नमो भगवते ओम ब्रह्मा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ओम श्रीम ह्रीम सरस्वती नमः हरि ओम तत्सर्ग श्री गुरुभ्यो नमः हरि ओम एंड वेलकम एवरीवन टू अनदर सेशन ऑफ गीता योगा टुडे वी बिल लर्न फोर्टी फाइव फोर्टी सिक्स एंड फोर्टी सेवन एंड आल्सो द एंडिंग गीत लोका With that, we'll be able to conclude the learning of the chapter one. As usual, you will hear Padmaji's voice, followed by my voice. You all can please repeat in mute when I am repeating. Aho. Aho. Bata. Bata. Mahat. Mahat. पापम पापम कर्तुम कर्तुम व्यवसिता व्यवसिता वयम वयम यत यत राज्य राज्य सुख सुख लोभेन लोभेन हन्तुम हन्तुम स्व स्व जनम जनम् उद्यताः अहो बत महत्पापम् अहो बत महत्पापम् कर्तुं व्यवसिता वयम् कर्तुं व्यवसिता वयम् यद्राज्यसुखलोभेन

कर्तुं व्यवसिता वयम् सुखलो स्वजनमुद्यताः सुखलोभेन हन्तुं स्वजनमुद्यताः अहो बत महत्पापम् वसीता वयम यद्रज्य सुखलोभेन हन्तुं स्वजन मुद्यता महत्प व्यवसीता व्यय यद्राज्य सुख लोभन हंत स्वजन मुद्यता ಅವರ್ ಓನ್ ಕಿಂಗ್ಸ್ ಮನ್ ಅಯ್ಯೋ ಭಯಾನಕ ಪರಿಣಾಮಗಳೊಂದಿಗೆ ಈ ಮಹಾಪಾಪವನ್ನು ಮಾಡಲು ನಾವು ನಮ್ಮ ಮನಸ್ಸನ್ನು ಮಾಡಿದ್ದೇವೆ ಎಂಬುದು ಎಷ್ಟು ವಿಚಿತ್ರವಾಗಿದೆ ರಾಜಭೋಗಗಳ ಆಸೆಯಿಂದ ಪ್ರೇರಿತರಾಗಿ ನಾವು ನಮ್ಮ ಸ್ವಂತ ಬಂಧುಗಳನ್ನೇ ಕೊಲ್ಲುವ ಉದ್ದೇಶ ಹೊಂದಿದ್ದೇವೆ ಯದಿ अप्रतिकारम अप्रतिकारम अशस्त्रम अशस्त्रम शस्त्र शस्त्र, शस्त्र? पाणयह पाणयह धार्टराष्ट्र धार्टराष्ट्र रणे रणे हन्युहु हन्युहु तत तत मे मे क्षेम क्षेम तरम तरम भवेत भवेत यदि माम प्रतीकारम् यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्यस् धार्तराष्ट्रारणे हन्यस् तन्मे क्षेमतरम् भवेत् तन्मे क्षेमतरम् भवेत् भवेत। यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः hanyos हन्योस् तन्मे क्षेमतरम् भवेत् धार्तराष्ट्रणे हन्योस् तन्मे क्षेमतरम् भवेत् यदि माम अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्यस्तन्मेक्षेमतरम् भवेत् यदि माम अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रा ರಣೇ ಹನ್ಯೋಸ್ ತನ್ಮೇ ಕ್ಷೇಮತರಂ ಭವೇತ್ ಇಟ್ ವುಡ್ ಬಿ ಬೆಟರ್ ಇಫ್ ವಿತ್ ವೆಪನ್ಸ್ ಇನ್ ಹ್ಯಾಂಡ್ ದ ಸನ್ಸ್ ಆಫ್ ಧೃತರಾಷ್ಟ್ರ ಕಿಲ್ ಮೀ ಅನ್ ಅಂಡ್ ಅನ್ ರೆಸಿಸ್ಟಿಂಗ್ ಆನ್ ದ ಬ್ಯಾಟಲ್ ಫೀಲ್ ಕೈಯಲ್ಲಿ ಆಯುಧಗಳನ್ನು ಹಿಡಿದುಕೊಂಡು ಧೃತರಾಷ್ಟ್ರನ ಪುತ್ರರು ನಿಶಸ್ತ್ರವಾಗಿ ಮತ್ತು ರಣರಂಗದಲ್ಲಿ w i r o d his a d h e Nananukondare Uttama Sanjaya Sanjaya Uwacha Uwacha Avam Avam Uktwa Uktwa अर्जुन अर्जुन संख्ये संख्ये रथ रथ उपस्थ उपस्थ उप उप वि सृज्य शरम, शरम चापम चापम शोक शोक संविग्न संविग्न मानसह मानसह संजय उवाच संजय उवाच एवमुक्त्वा अर्जुन संखे एवमुक्त्वा अर्जुन संखे रथोपस्थ उपाविशत् रथोपस्थ उपाविशत् विसृज्य सशरं चापम् विसृज्य सशरं चापम् शोकसंविघ्नमानसः शोकसंविघ्नमानसः सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य स चापम् शोकसंविघ्नमानसः विसृज्य सशरं चापम् शोकसंविघ्नमानसः सञ्जय उवाच एवमुक्त्वार्जुनसङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापम् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः

श्रीमत् श्रीमत् भगवत भगवत सु ब्रह्म ब्रह्म विद्यायां विद्यायां योग योग शास्त्रे शास्त्रे श्रीकृष्ण श्रीकृष्ण अर्जुन अर्जुन संवादे संवादे अर्जुन अर्जुन विषाद विषाद योगो योगो नाम नाम प्रथमो प्रथमो अध्यायः अध्यायः ओम तत्सदिति ओम तत्सदिति श्रीमद् भगवद् गीतासु उपनिषत्सु श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन विषाद योगो नाम प्रथमो ध्यायः ओम ट्रुथ इज दस एंड्स द फर्स्ट चैप्टर ऑफ द भगवद गीता उपनिषद एंटाइटल्ड योगा ऑफ अर्जुनास ग्रीफ व्हिच कंटेन्स द ब्रह्म विद्या योग शास्त्रास इन द फॉर्म ऑफ अ डायलॉग बिटवीन श्री कृष्णा ಫಾರ್ ಇರೇಸಿಂಗ್ ದಿಟಿ ಸೆಲ್ಫ್ ವರ್ಲ್ಡ್ ಓಂ ಸತ್ಯವೇ ಹೀಗೆ ಬ್ರಹ್ಮವಿದ್ಯೆ ಯೋಗಗಳನ್ನು ಉಳ್ಳ ಶ್ರೀಕೃಷ್ಣ ಮತ್ತು ಅರ್ಜುನನ ನಡುವಿನ ಸಂಭಾಷಣೆಯ ರೂಪದಲ್ಲಿರುವ ಅರ್ಜುನನ ದುಃಖದ ಯೋಗ ಎಂಬ ಶೀರ್ಷಿಕೆಯ ಭಗವದ್ಗೀತೆ ಉಪನಿಷತ್ನಲ್ಲಿ ಮೊದಲ ಅಧ್ಯಾಯವು ಮುಗಿಯುತ್ತದೆ ಇಲ್ಲಿ ಬ್ರಹ್ಮವಿದ್ಯೆ ಎಂದರೆ ಜೀವ ಜಗತ್ ಮತ್ತು ಈಶ್ವರ ಇವರ ಏಕತ್ವದ ಜ್ಞಾನ ಅಥವಾ ಅದ್ವೈತ ಜ್ಞಾನ ಯೋಗಶಾಸ್ತ್ರ ಎಂದರೆ ನಾನು ಮತ್ತು ಪ್ರಪಂಚ ಎಂಬ ದ್ವಂದ್ವದ ಭಾವವನ್ನು ಅಳಿಸುವ ತಂತ್ರದ ಜ್ಞಾನ ಹಿಯರ್ ಉಪ ಕ್ಯಾನ್ ಬಿ ಅಂಡರ್ಸ್ಟುಡ್ ಆಸ್ ಸಿಟ್ಟಿಂಗ್ ಡೌನ್ ನಿಯರ್ ಅ ಸೆಲ್ಫ್ ರಿಯಲೈಸ್ಡ್ ಗುರು ಆರ್ ಕಲ್ಮಿನೇಷನ್ ಆಫ್ ಆಲ್ ನೋಯಿಂಗ್ ಆರ್ ಎಂಡ್ ಪಾರ್ಟ್ ಆಫ್ ವೇದಾಸ್ ಲಿ ಉಪ ಅಂದರೆ ಸತ್ಯ ಸಾಕ್ಷಾತ್ಕಾರ ಪಡೆದ ಗುರುವಿನ ಬಳಿ ಕುಳಿತುಕೊಳ್ಳುವುದು ಅಥವಾ ಎಲ್ಲಾ ತಿಳುವಳಿಕೆಯ ಪರಾಕಾಷ್ಠೆ ಅಥವಾ ವೇದಗಳ ಅಂತಿಮ ಭಾಗ ಎಂದು ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्ति शान्तिशान्तिशान्तिः ऊङ्कं करोति वाचालं पङ्गुं लङ्घयते गिरिम् यत् कृपातमहं वन्दे परमानन्द लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरि ॐ तत्सत् श्रीगुरुभ्यो नमः सर्वं श्रीकृष्णार्पणमस्तु हरि ओम् एव्रिवन् थेङ्क् फार् जाय्निङ्ग् टुडे